नमो नमः। नमो नमः। नमो नमः। गतकक्षायाम् अस्माभिः विधिसामान्यलक्षणं पठितम्। यदा विधिः प्रमाणान्तरेण अप्राप्तस्य प्रयोजनवद् अर्थस्य विधानं करोति इति वयं ज्ञातवन्तः। ततः परं गुणविधिः कः, गुणविधेः किं स्वरूपं, यत्र तु कर्म मानान्तरेण प्राप्तं तत्र तदुद्देशेन गुणमात्र विधानं। यत्र कर्मणः प्राप्ति अन्येन केनापि विधिवाक्येन पूर्वमेव संजाता अस्ति, पूर्वमेव कर्मणः विधानं जातम् अस्ति, तत्र यदि तस्य कर्मणः पुनः श्रवणं भवति, यथा अग्निहोत्रं जुहोति इत्यत्र हू धात्वर्थः होमः कर्म, तस्य प्राप्तिः अग्निहोत्रं जुहोति इति वाक्येन जाता, किंतु दध्ना जुहोति इति वाक्ये पुनः हू धात्वर्थः होम एव। इदानीं होमस्य विधानं तु पूर्वतनवाक्येन एव संजातम् इति कृत्वा अत्र होमोद्देशेन गुणमात्रविधानम् एव स्वीक्रियते। एषः गुणविधिः। गुणविधिः अस्माभिः पठितः। तस्य गुणविधेः उदाहरणं दध्ना जुहोति इति उदाहरणम् अपि अस्माभिः पठितम्। इदानीं ततः किञ्चित् अग्रे चलामः। दृश्यते वा इदानीं? आम् महोदय। अरे सच विधिः मीमांसा न्याय प्रकाशकारेण विधेय दृशा त्रिविधः वर्णितः अस्ति। प्रधान विधि ते अग्निहोत्रं जुहुयात् स्वर्गकामः इति उदाहरणं, गुणविधिः दध्ना जुहोति इति उदाहरणम्। इदानीम् अग्रे विशिष्टविधिः निरूप्यते। तस्य उदाहरणम् अस्ति सोमेन यजेत। यत्र तु उभयम् अप्राप्तं तत्र विशिष्टं विधत्ते। यत्र तु उभयम् अप्राप्तम्, उभयं नाम किं? कर्म अपि अप्राप्तं, गुणः अपि अप्राप्तः। नाम कर्मणः विधानमपि पूर्वं केनापि वाक्येन न जातमस्ति, गुणस्यापि विधानं पूर्वतः नास्ति। यथा दध्ना जुहोति इत्यत्र किम् आसीत्? कर्मणः विधानम् अग्निहोत्रं जुह्यात् स्वर्गकामः इति वाक्येन पूर्वमेव कृतमासीत्, किन्तु अथवा अग्निहोत्रं जुह्यात् स्वर्गकामः इत्यत्र प्रधानविधिः यत्र वर्णितः तत्र तु कर्मणः एव अप्राप्तिः आसीत्, कर्मणः विधानं पूर्वतः न आसीत्, तस्य केवलं कर्मणः एव विधानं तत्र अभीष्टम् आसीत्। इदानीं यत्र तु उभयम् अप्राप्तम् इत्युक्ते किं कर्म कर्तव्यम् इत्यपि न ज्ञायते, तस्य कर्मणः द्रव्यं किम् अथवा देवता का, तस्य गुणः किम् इत्यपि न ज्ञायते। तर्हि गुणकर्मणोः द्वयोः यत्र पूर्वतः प्राप्तिः नास्ति तत्र विशिष्टं विधत्ते, विशिष्टस्य विधानं स्वीक्रियते। अत एव एषः विधिः विशिष्टविधिः इति उच्यते। तदुक्तं न चेद अन्येन शिष्टाः इति। शिष्टा उपदिष्टा इत्यर्थः। शिष्टम् इत्युक्ते उपदिष्टम्। यथा उदाहरणेन स्पष्टं भविष्यति, सोमेन यजेत, सोमेन यजेत इति उदाहरणं। कस्य उदाहरणं?
विशिष्ट विधेः उदाहरणम् उदाहरणवाक्यम्। अत्र कस्य विधानं क्रियते? सोम विशिष्ट यागस्य विधानं क्रियते। अतएव एषः विशिष्ट विधिः इति उच्यते। पश्यन्तु, अत्र सोमेन यजेत् इत्यस्मिन् वाक्ये त प्रत्ययेन किमुच्यते? त प्रत्ययेन भावना उच्यते। तर्हि भावयेत् इति शाब्दबोधः। तत्र अत्र धात्वर्थः धातुः अस्ति। कः धातुः? यज, दान, देव पूजा संगति करणार्थेषु प्रयुज्यते। तत्र यज धात्वर्थः यागः। स च यागः करणत्वेन अन्वयं प्राप्नोति। तर्हि अत्र तात्पर्यं किम् अभवत्? इष्टभावनायां यागः करणं भविष्यति। यज धात्वर्थः यागः। तर्हि यागेन इष्टं भावयेत्। यजेत इति पदस्य तात्पर्यं किम् अभवत्? यागेन इष्टं भावयेत्। यागः कर्म विशेषः। तर्हि कर्मणः अत्र विधानम् अस्ति, किन्तु पूर्वतनपदं यदस्ति सोमेन इति, अत्र तृतीया विभक्ति उक्ता। सोमः इति सोम इति द्रव्य विशेषः। अहं पूर्वमपि उक्तवान्, द्रव्यं देवता च यागस्य अंगद्वयम्। यागः गुणी, द्रव्यं तु तस्य गुणं भवति। अतः सोमगुण विशिष्टः यागः अस्ति इति ज्ञायते। तर्हि सोमगुणस्य अपि विधानम् अत्रैव अस्ति, अस्मिन्नेव वाक्ये अस्ति। इदानीम् इत्यत्र सोमयागयोः अप्राप्तत्वात् पूर्ववाक्येन केनापि न तु सोमस्य विधानमस्ति न तु यागस्य विधानमस्ति। तर्हि सोमस्य अपि अप्राप्तिः अस्ति पूर्वतः, यागस्य अपि अप्राप्तिः अस्ति। उभयमपि अज्ञातार्थमेव। तर्हि सोमयागयोः अप्राप्तत्वात् अत्र सोम विशिष्ट यागस्य विधानं स्वीक्रियते। इत्युक्ते किम्? सोमवता यागेन इष्टं भावयेत् इति वाक्यार्थबोधः स्वीकरणीयः, इति शाब्दबोधः स्वीकरणीयः। सोमवता यागेन इष्टं भावयेत्। इष्टभावनायाम् अत्र यागः करणं, यद् विधेयं तत् करणं भवति। तर्हि यागस्य इष्टभावनायां करणत्वेन अन्वयः इष्यते। तर्हि यागेन इष्टं भावयेत् इति यजेत पदस्यार्थः। इदानीं का समस्या अभवत्? सोमेन इति पदस्य कथम् अन्वयः कर्तव्यः? यतोहि सोमेन इत्यत्रापि करणवाचकम्, इत्यत्र करणवाचिका तृतीया विभक्ति पठिता। सोम इति पदमस्ति, प्रकृतिः अस्ति, तत्र टा इति प्रत्ययः इन्। तर्हि अत्र सोमेन इत्यत्र करणवाचिका तृतीया विभक्ति, नाम सोमेन यागं भावयेत् इति तात्पर्यं भवेत्, किन्तु यागस्य विधानं तु पूर्वं न जातम्, अतः यागस्य विधानम् इदानीं करणीयम्। अतः शाब्दबोधः तु स्वीकरणीयः, यागेन इष्टं भावयेत् इति। पुनः सोमस्य का गतिः? तर्हि अत्र सोमपदे मत्वर्थलक्षणा क्रियते। सोमवता यागेन, अत्र मूलवाक्ये वत् इति सोमवत् इति नास्ति, सोमेन अस्ति। सोमशब्दे तृतीया विभक्ति अस्ति। इदानीम् अस्माभिः सोमशब्दस्य स्थाने किं कृतं? सोमवत्। तृतीया विभक्ति उभयत्र समानं। सोमवता यागेन इष्टं भावयेत् इति। तर्हि अत्र सोम विशिष्ट यागस्य विधानं कृतम्, न च उभय विधाने वाक्यभेदः। अत्र पूर्वपक्षी एतत् कथयितुं शक्यते, अत्र तु कथयितुं शक्नोति यद् अत्र तु सोमस्यापि विधानमस्ति, यागस्यापि विधानमस्ति, तर्हि उभय विधानमस्ति।
भवन्तः मीमांसकाः कथयन्ति उभयविधाने वाक्यभेदः। वाक्यभेदः इति शब्दस्य अर्थं जानन्ति खलु? भेदः वाक्यं भिन्नं भवति। भेदः इत्युक्ते किं? वाक्यस्य खण्डनं क्रियते, नाम वाक्यभेदः। वाक्यं द्विधा विभज्यते, भज्यते, तर्हि पृथक् पृथक् वाक्यं भवति। अरे एकं वस्तु अस्ति, तस्य भागद्वयं क्रियते, तर्हि तत्र भेदः क्रियते, तर्हि तद्वयं भविष्यति, तर्हि वाक्यद्वयं भविष्यति इति। किमर्थम् एवं वदन्ति? न केवलं प्रकृतिः प्रयोक्तव्या न चापि प्रत्ययः इति न्यायः अस्ति। इदानीं किं सोमस्य विधानं करणीयं चेत् तस्य करणत्वेन अन्वयः करणीयः। तर्हि किं भविष्यति? सोमस्य विधाने इष्टे सति सोमेन यागं भावयेत् इति अन्वयः भवेत्। यागस्य विधानं यदि इष्टमस्ति तर्हि यागेन इष्टं भावयेत् इति अन्वयः भवेत्। तर्हि इत्युक्ते किम् अभवत्? अत्र सोमेन यागं भावयेत् इति एकं वाक्यं, यागेन इष्टं भावयेत् इति अन्यद् वाक्यम् इति वाक्यभेदः। तर्हि शास्त्रकारः कथयति न च उभयविधाने वाक्यभेदः। अत्र वाक्यभेदः नास्ति। किमर्थम्? अत्र द्वयोः विधानं नास्ति, विशिष्टस्य एकत्वात्। सोम विशिष्ट यागस्य एकस्य एव विधानम् अस्ति। स्पष्टमस्ति? न च उभयविधाने वाक्यभेदः इति। पश्यन्तु तात्पर्यम् एतस्य पश्यन्तु। यथा अग्निहोत्रं जुहोति इत्यत्र कर्मणः होमस्य विधानं, यथा च दध्ना जुहोति इत्यत्र गुणस्य, अत्र होमस्य कर्मणः विधानं नास्ति, गुणस्य दधिद्रव्यस्य विधानं पृथक् पृथक् वाक्येन कृतम्। एकेन वाक्येन कर्मणः विधानं कृतम्, अपरेण वाक्येन गुणस्य विधानं कृतम्। अग्निहोत्रं जुहोति इति वाक्येन कर्मणः विधानं कृतम्, दध्ना जुहोति इति वाक्येन गुणस्य दधिद्रव्यस्य विधानं कृतम्। तथा सोमेन यजेत इत्यत्र कर्मणः गुणस्य च प्रापकम् अन्यत् किमपि वाक्यं न उपलभ्यते। एकमेव वाक्यम् उपलभ्यते, सोमेन यजेत। तत्र गुणस्यापि विधानम् अस्ति, कर्मणः अपि विधानम् अस्ति, किन्तु द्वयोः विधानं स्वीकर्तुं न शक्यते। किमर्थम्? उभयविधाने वाक्यभेदः भवति। अतः अत्र गुणविशिष्टकर्मणः विधानं सोमेन यजेत इति एकेन एव वाक्येन स्वीक्रियते। अत्र सोमस्य यागर्थत्वात् तस्य साधनत्वम्, अतः शाब्दबोधे सोमस्य विशेषणत्वेन यागस्य च विशेष्यत्वेन प्रयोगः। सोमवता यागेन इष्टं भावयेत् इति। इतः परं शास्त्रकारः मत्वर्थलक्षणनिरूपणं करिष्यति। मत्वर्थलक्षणनिरूपणं नाम किं? विशिष्टविधौ च मत्वर्थलक्षणा। सोमपदेन मत्वर्थो लक्ष्यते, न हि मत्वर्थलक्षणं विना सोमस्य अन्वयः संभवति। एतत् पंक्तित्रयं पठितम्। मतु अर्थे लक्षण, मत्वर्थलक्षण। मत्वर्थं जानन्ति खलु? मतु प्रत्ययस्य प्रयोगः क्रियते। यथा धनेन युक्तः कश्चित् जनः अस्ति तर्हि सः धनवान् अस्ति, अत्र मत्वर्थप्रत्ययः अस्ति, श्रीमान्, धनवान् इत्यादि। तथैव एषः यागः सोमवान्, अतः एव सोमवता यागेन इति मत्वर्थलक्षणा कृता। सोमपदे मत्वर्थलक्षणा कृता। तस्य निरूपणम् अग्रे मीमांसान्यायप्रकाशकारः करिष्यति। किमर्थं सोमपदेन मत्वर्थः लक्ष्यते? यतोहि मत्वर्थलक्षणां विना सोमस्य अन्वयः न संभवति। सोमस्य अन्वयः न संभवति इति कारणतः सोमपदे मत्वर्थलक्षणा अवश्यं कर्तव्या। अतः एव विशिष्टविधौ मत्वर्थलक्षणा क्रियते। पश्यन्तु किमर्थं न संभवति?
मत्वर्थलक्षणां विना अन्वयः द्विविधः भवितुम् अर्हति। सामानाधिकरण्येन अन्वयः भविष्यति, समानविभक्तिकत्वं यत्र अस्ति, यथा सोमेन यागेन उभयत्र समानविभक्ति, तर्हि एतत् सामानाधिकरण्येन अन्वयः। सोमेन यागेन इष्टं भावयेत् इति एकः प्रकारः अस्ति। पुनः अथवा यदि वैयधिकरण्येन यदि अन्वयः कर्तव्यः तर्हि यागेन सोमं भावयेत् इति अन्वयः भवेत्, अथवा सोमेन यागं भावयेत् इति अन्वयः भवेत्। इदानीं सामानाधिकरण्येन अन्वये कृते कः दोषः अस्ति, वैयधिकरण्येन च अन्वये कृते कः दोषः भवति, किमर्थं मत्वर्थलक्षणा अवश्यं स्वीकरणीया इति विषयः निरूप्यते। पश्यन्तु, सामानाधिकरण्येन यदि अन्वयः क्रियते तर्हि वाक्यस्य स्वरूपं किं भविष्यति? सोमेन यागेन इष्टं भावयेत् इति अन्वये कृते प्रथमः दोषः भवति उभयविधाने वाक्यभेदः। उभयविधाने वाक्यभेदः। उभयस्य कस्य विधानमस्ति? मया उक्तं खलु, यत् करणं तद् विधेयं भवति। इदानीं सोमेन इष्टं भावयेत् इति एकं वाक्यम् अभवत्, पुनः यागेन इष्टं भावयेत् इति अन्यत् वाक्यम् अभवत्, तर्हि वाक्यभेदः अभवत्। उभयस्य विधानम् अभवत् खलु, उभयमपि तृतीया करणवाचकविभक्त्या उक्तम्, अतः यत् करणमस्ति तद् विधेयमस्ति इति कारणतः सोमस्यापि विधानं क्रियते, यागस्य अपि विधानं क्रियते। तर्हि सोमेन इष्टं भावयेत् इत्यपि भविष्यति, यागेन इष्टं भावयेत्, अत एव उक्तं खलु सोमेन यागेन इष्टं भावयेत्। तर्हि वाक्यभेदः अभवत्। इत्युक्ते किं? वाक्यद्वयम् अभवत्। एकं तु सोमेन इष्टं भावयेत् इति एकं वाक्यं, द्वितीयं वाक्यं किम् अभवत्? यागेन इष्टं भावयेत्। इदानीं श्रुतिः तु एकं वाक्यम् उक्तवती, सोमेन यजेत। भवतः कः अर्थः स्वीकृतः? सोमेन इष्टं भावयेत् इत्यपि यागेन इष्टं। तर्हि यद् एकं वाक्यम् आसीत् तस्य वाक्यद्वयं कृतं। तस्य द्वयम्, एकस्य द्वयं कदा भविष्यति? यदा एकस्य भेदः क्रियते। भेदे कृते एकः द्वयं भविष्यति, तर्हि उभयविधाने वाक्यभेदः भविष्यति इति स च दोषः अस्ति। अतः उभयविधाने वाक्यभेदः इति प्रथमः दोषः। द्वितीयं किं? सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्यापातः। द्वितीयः दोषः, सोमस्य प्राधान्यापातः। पश्यन्तु, इदानीं तु यागः प्रधानम् अस्ति, कर्म प्रधानं भवति। तस्य कर्मणः यद् गुणमस्ति, गुण इत्युक्ते गौणं भवति, अत एव गुणः इति उच्यते, गुणम् इति उच्यते। तर्हि सोमद्रव्यं तु यागस्य अंगिनः गुणिनः प्रधानस्य गुणविशेषः अस्ति। गुणमस्ति इत्युक्ते गौणमस्ति। यद् गौणमस्ति तस्य प्राधान्यम् इदानीं प्रतिपाद्यते। किमर्थं? सोमेन इष्टं भावयेत्, साक्षात् अन्वयः अस्ति इष्टभावनायाम्। अतः यथा यागः फलभावनायाः करणं, तथा सोम अपि फलभावनायाः करणं। सोमेन यागेन इष्टं भावयेत् इति अन्वये कृते। अतः सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्य इष्टभावना, फलभावना इत्युक्ते इष्टभावना, इष्टं भावयेत् इति फलभावना। इष्टं भावयेत्, केन इष्टं भावयेत्? सोमेन इष्टं भावयेत् इति भवति। इदानीं किं? यद्यपि किम् अपेक्षितम् आसीत्, यागेन इष्टं भावयेत् इत्येव सिद्धान्तः अस्ति, किन्तु इदानीं किम् अभवत्? यथा यागेन इष्टं भावयेत् इति अस्ति, तथा सोमेन इष्टं भावयेत् इत्यपि अभवत्। तर्हि यागवत् फलभावनाकरणत्वेन सोमस्यापि प्राधान्यं, सोमस्य प्राधान्यापातः भवति। किन्तु सोमः तु प्रधानं नास्ति, गुणमस्ति। इदानीं किं? सोमस्य यदि प्राधान्यं स्वीक्रियते तर्हि
यद गुणानां परार्थत्वात्, ये गुणाः भवन्ति ते परार्थाः भवन्ति, न तु प्रधानम्। यदि सोमस्य प्राधान्यं स्वीक्रियते तर्हि तस्य सोमस्य परार्थत्वं न भवति, तस्य अनुपपत्तिः भवति। परार्थत्वं नाम यागार्थत्वं। तर्हि सोमस्य यागार्थत्वानुपपत्तिः तृतीयः दोषः उक्तः। सोमस्य या इदानीं सोमेन यागं भावयेत् इति क्रियते चेत् सोमः यागाय अस्ति इति ज्ञायते, किन्तु सोमेन यागेन इष्टं भावयेत् इति सामानाधिकरण्येन अन्वयः क्रियते चेत् सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्यापातः सञ्जातः, तेन तस्य सोमस्य गुणस्यापि या गुणस्यापि सोमस्य यागार्थत्वं न भविष्यति। किमर्थं? प्राधान्यापातः सञ्जातः। यत् प्रधानं भवति तत् परस्मै न भवति। यद् गुणानां परार्थत्वात्, गुणाः भवन्ति ते परार्थाः भवन्ति। इदानीं किं भवतु नाम सोमस्य प्राधान्यं भवतु। अरे सोमस्य प्राधान्यं भविष्यति चेत् यागे द्रव्यं किं भविष्यति? यागे द्रव्यस्य अनुपपत्तिः भविष्यति। चतुर्थः दोषः उक्तः। तर्हि प्रथमः दोषः उभयविधाने वाक्यभेदः। द्वितीयः दोषः सोमस्य यागवत् फलभावनाकरणत्वेन प्राधान्यापातः इति द्वितीयः दोषः। यदि प्राधान्यापातः भवति, यदि सोमस्य प्राधान्यं स्वीक्रियते तर्हि सोमस्य यागार्थत्वं न भवति इति तृतीयः दोषः। तस्य अनुपपत्तिः जायते, सोमस्य यागार्थत्वम् अनुपपद्यते। चतुर्थः दोषः, तेन किं भवति? यदि सोमः यागार्थः नास्ति, सोमस्य यागार्थत्वं न भवति, तर्हि यागे द्रव्यं किं भविष्यति? इदानीं सोमद्रव्यं नास्ति तर्हि द्रव्यं किम् अस्ति? यागे द्रव्यस्य अनुपपत्तिः, यागे द्रव्यानुपपत्तिः इति चतुर्थः दोषः भवति। पञ्चमः दोषः उच्यते प्रत्ययवाच्य फलभावनायाः। प्रत्यय इत्युक्ते यजेत इत्यत्र प्रत्ययेन वाच्या उच्यते या फलभावना इष्टं भावयेदिति, तस्याः फलभावनायाः समानपदोपात्तेन यागेन। इदानीं पश्यन्तु, त यजेत, सोमेन यजेत इति वाक्ये त प्रत्ययस्य अर्थः अभवत् किम्? इष्टं भावयेत्। इदानीं भावना अस्ति तर्हि वयं जानीमः यत् प्रत्येकं भावनायाः साध्याकांक्षा भवति, साधनाकांक्षा भवति, करणाकांक्षा भवति। इदानीं फलभावना अस्ति इत्युक्ते साध्यं किम्? इष्टं भावयेत्। तर्हि इष्टं स्वर्गविशेषः साध्यम् अभवत्, साध्याकांक्षा निवृत्ता। इदानीं साधनाकांक्षा अभवत्। का साधनाकांक्षा? केन इष्टं भावयेत्? तर्हि यजेत, त प्रत्ययेन वाच्याया फलभावना तत्र समानपदोपात्त। यजेत इति एतस्मिन्नेव पदे यज् धात्वर्थः यः यागः अस्ति तेन तस्याः करणाकांक्षायाः निवृत्तिः भवति। समानपदोपात्तेन यागेन करणाकांक्षा निवृत्तत्वेन, करणाकांक्षा निवृत्ता। केन इष्टं भावयेत्? यागेन इष्टं भावयेत् इति करणाकांक्षा पूरिता अभवत्। इदानीं करणस्य आकांक्षा निवृत्ता चेत् भिन्नपदोपात्तस्य सोमस्य करणत्वेन कथम् अन्वयः भविष्यति? यदि आकांक्षा एव नास्ति, आकांक्षां विना तु अन्वयः न सम्भवति। अनाकांक्ष परस्परं साकांक्षं भवति खलु, वाक्ये पदानि परस्परं साकांक्षाणि भवन्ति। इदानीम् इष्टं भावयेत्, एतत् साकांक्षम् अस्ति। किं? केन इष्टं भावयेत् इति आकांक्षा अस्ति। सा आकांक्षा केन पूरिता? यागेन पूरिता। यागेन इष्टं भावयेत्। इदानीम् आकांक्षा एव नास्ति, तर्हि सोमेन इत्यस्य इष्टं भावयेत् इत्यत्र अन्वयः एव कथं भविष्यति? यतोहि इष्टभावनायां तु यागस्य अन्वयः अभवत्। इदानीं कस्यापि पिपासा अस्ति, सः वदति अहं जलं पातुम् इच्छामि। तत्र द्वौ जनौ एतद् वाक्यं श्रुतवन्तौ। प्रथमः यः आसीत् तस्य हस्ते जलम् आसीत्, सः दत्तवान्।
स्वीकरोतु भो, एषः जलं पीतवान्, एतस्य पिपासा निवृत्ता। तावत् किम् अभवत्, द्वितीयः अपि कुतश्चित् जलम् आनीय तत्र उपस्थितः। भो महोदय, भवान् उक्तवान् जलं पिबतु, जल पिपासा अस्ति इति, अतः कृपया जलं पिबतु। एषः वदति अहं पीतवान्, इदानीं पिपासा नास्ति, तस्य अन्वयं न करोति, तद् जलं न स्वीकरोति। तर्हि इष्टभावनायां या करणाकाङ्क्षा आसीत् तस्याः करणाकाङ्क्षायाः निवृत्ति समानपदोपात्तेन, समीपे यः व्यक्तिः आसीत् सः पूर्वं जलं दत्तवान्, तर्हि समानपदोपात्तेन यागेन करणाकाङ्क्षा निवृत्ता। अतः भिन्नपदोपात्तस्य सोमस्य कथं करणत्वेन अन्वयः भविष्यति इति अनुपपत्तिः। एवं सामानाधिकरण्येन अन्वये पञ्चदोषाः एते सम्भवन्ति इति शास्त्रकारस्य अभिप्रायः। स्पष्टं वा एतद् ज्ञानसिन्धो? आम् स्पष्टमस्ति। अस्तु, स्पष्टमस्ति। तर्हि श्वः वैयधिकरण्येन अन्वये कृते सति के दोषाः सम्भवन्ति इति एतस्मिन् विषये वयं विचारं करिष्यामः। अद्य एतावदेव। अस्तु, नमो नमः, सर्वेभ्यः धन्यवादाः।